प्रतिभायाः आश्रयः। दृढव्रती त्रिविक्रमः पुनरपि वृक्षस्य समीपं गतवान्। वृक्षस्य शाखायां लम्बमानं शवं स्कन्धे आरोप्य अधः आगतवान्। ततः यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान् च। तदा शवान्तर्गतः वेतालः अवदत्, अये राजन्, भवतः सङ्कल्पशक्तिः साहसप्रवृत्तिः च अपूर्वा एव। कठिनातिकठिनं कार्यं कर्तुम् अपेक्षिता अदम्या शक्तिः, अनन्तं लक्ष्यं साधयितुम् अपेक्षिताः धैर्यसाहसादयः च भवतः सन्ति। भवादृशः जनः विरलः एव लोके। एतादृशः अपि भवान् यं मार्गम् अनुसरन् अस्ति तद्विषये अस्ति मम विप्रतिपत्तिः। यदर्थं भवान् एवम् अर्धरात्रे घोरे श्मशानमार्गे एतावन्तं परिश्रमं कुर्वन् अस्ति, तस्य लक्ष्यस्य एव यदि अस्पष्टता, तर्हि प्रयत्नः कथं वा सफलः भवेत्? सर्वप्रयत्नस्य अनन्तरम् अन्ते फलम् अप्राप्य विवेकशर्मा इव भवान् अपि निराशः न भवेत् खलु? भवतः विवेकस्य जागरणार्थं मार्गायासपरिहारार्थं च विवेकशर्मणः कथां श्रावयामि, श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। साहित्यपुरे विवेकशर्मा नाम कश्चन कविः पूर्वं निवसति स्म। उत्तमानि काव्यानि रचयति स्म सः। वस्तुतः सः महाकविः एव, किन्तु महाकवेः यादृशी प्रसिद्धिः कीर्तिः च भवेत् तादृशी तस्य न आसीत्। सः तादृशीं प्रसिद्धिं न इच्छति स्म अपि, किन्तु सः मम काव्यम् अधिकाधिकजनाः पठेयुः, ततः प्रेरणां प्राप्य ते समाजकार्ये देशसेवायां च निरताः भवेयुः इति तु इच्छति स्म। किन्तु वस्तुस्थितिः तादृशी न आसीत्। सामान्यजनान् न प्राप्नुवन्ति स्म तदीयानि काव्यानि। प्रचारः अस्ति चेदेव काव्यं सामान्यान् जनान् प्राप्नुयात्। प्रचारार्थं कोऽपि धनिकः आदौ आश्रयणीयः। धनिकस्य साहाय्येन राष्ट्रस्तरीयम् एकं साहित्यसम्मेलनम् आयोजनीयम्। तत्र भवतः काव्यानां पठनं भवेत्। विमर्शकाः तस्य विमर्शं कुर्युः। पत्रिकासु भवत्काव्यस्य विमर्शः परिचयः च प्रसारितः स्यात्। तदा सामान्याः जनाः भवदीयकाव्येषु आसक्तिं प्रदर्शयेयुः इति एकः हितचिन्तकः विवेकशर्माणं सूचितवान्। एतत् अनङ्गीकुर्वन् विवेकशर्मा उक्तवान्, गुणोत्कर्षद्वारा एव काव्यस्य प्रचारः भवेत् इति मम इच्छा। भवता सूचितः मार्गः न प्रशस्तः। यथा पुष्पस्य सौगन्ध्यं प्रचारं विना अपि जनैः ज्ञायते, सूर्यस्य किरणाः यथा सर्वान् स्पृशन्ति, तथा भवेत् मम काव्यस्य ख्यातिः इति। अत्रान्तरे राजा प्रगल्भवर्मा उद्घोषितवान्, अहम् एकं महाकाव्यं रचयितुम् इच्छामि। अन्यस्य महाकवेः साहाय्येन यः प्रतिभाशाली महाकविः काव्यरचनाकार्ये मम साहाय्यं करिष्यति, तस्मै पारितोषिकाणि दास्यन्ते, राष्ट्रस्तरे सम्मानः करिष्यते च इति। एताम् उद्घोषणं श्रुत्वा विवेकशर्मणः मित्रम् अवदत्, एषः सुवर्णावकाशः भवते। विनाश्रयाः नाशोभन्ते पण्डिताः वनिताः लताः इति भवता अपि ज्ञायते एव। प्राप्तः अयम् अवसरः न परित्यक्तव्यः।
अचिरात् एव राजधानीं गत्वा महाराजः दृश्यताम् इति। मित्राणाम् अनुरोधं पुरस्कुर्वन् विवेकशर्मा राजधानीं गत्वा महाराजेन मिलितवान्। राजा स्वरचिताः काश्चन कृतीः विवेकशर्मणे दत्त्वा तदीयाः कश्चन कृतीः स्वयं स्वीकृत्य मम कृतीनाम् अध्ययनं कृत्वा भवान् स्वाभिप्रायं प्रकटयतु। अहम् अपि भवतः कृतीः अधीत्य मदीयम् अभिप्रायं कथयिष्यामि। सप्ताहानन्तरम् आवाम् अभिप्रायविनिमयं कृत्वा अग्रिमपदानि निश्चेष्यामः इति सूचितवान्। अतिथिगृहे विवेकशर्मणः वासार्थं व्यवस्था उपकल्पिता। तस्मिन् भवने अन्ये अपि कवयः इतः पूर्वम् आगताः वसन्ति स्म। विवेकशर्मा राज्ञः कृतीः एकदिनाभ्यन्तरे एव पठितवान्। अवशिष्टेषु दिनेषु अन्यकविभिः वार्तालापं कुर्वन् तेषां गुणावगुणं परिशीलयितुम् उद्युक्तः अभवत् सः। केषाञ्चित् युवकवीनां काव्यानि परिशील्य सः स्वाभिप्रायं प्रकटितवान्। भवतां काव्यस्य वस्तु, विषयः, विस्तारः, ज्ञानं च उत्तमम् अस्ति, किन्तु काव्यशैली दुर्बला दृश्यते। अभिव्यञ्जनकौशल्यं पूर्णपरिष्कृतं न दृश्यते। पदपाकः दुर्बलः। आत्मभूतस्य विषयस्य अनुगुणं निरूपणशैलीरूपं कलेवरम् अपि उत्कृष्टं भवति चेदेव काव्यस्य प्राशस्त्यं वर्धते। एतदर्थं योग्यस्य गुरोः मार्गदर्शने कठिनपरिश्रमः करणीयः भवेत् इति। विवेकशर्मणः अभिप्रायः यद्यपि प्रियः न आसीत्, तथापि तस्य श्रवणात् ते कवयः न असन्तुष्टाः, यतः स च वस्तुनिष्ठः पक्षपातरहितः च आसीत्। अतः ते तृप्तिं प्राप्तवन्तः। कश्चन कविः अवदत्, भवता यादृशाः कविगुणाः सूचिताः ते सर्वे अस्मद्गुरौ सन्ति, किन्तु सः अत्र उपस्थातुं न इष्टवान्। अस्मान् प्रेषितवान् अस्ति सः इति। यदि भवतां गुरुवर्यः अत्र उपस्थितः भवेत् तर्हि वरम् अभविष्यत्। राजा प्रतिभावतः महाकवेः सहयोगेन काव्यं रचयितुम् इच्छति। अतः भवतां गुरुदेवस्य सहयोगः अत्र निश्चयेन लाभकरः अभविष्यत् इति उक्तवान् विवेकशर्मा। तदा अपरः कविः उक्तवान्, महाकवेः सहयोगः इष्यते इति राज्ञा घोषितम् इति तु सत्यम्, किन्तु वस्तुस्थितिः अन्या एव अस्ति। अतः एव अस्मद्गुरुवर्येण न आगतम्। राजास्थानस्य विषयं भवान् पूर्णतः न जानाति इति मन्ये इति। राजास्थानस्य किं तत् वैशिष्ट्यम् इति कुतूहलेन पृष्टवान् विवेकशर्मा। किन्तु कोऽपि विस्तरेण वक्तुं सिद्धः न आसीत्। महान् अनुरोधः यदा कृतः तदा कश्चित् कविः सर्वं विवृतवान्। ततः विवेकशर्मणा ज्ञातं तु एतावत्, राजा प्रगल्भवर्मा न श्रेष्ठः कविः, किन्तु महाकविः इति ख्यातिः प्राप्तव्या इति तस्य प्रबला इच्छा अस्ति। आछात्रजीवनात् सः काव्यरचनायां विशेषपरिश्रमं कुर्वन् अस्ति, किन्तु कविप्रतिभा तस्मिन् अल्पा। अतः कठोरपरिश्रमस्य अनन्तरं महतः समयस्य व्ययस्य अनन्तरं च अल्पा दक्षता प्राप्ता तेन। सः युवराजः आसीत् इत्यतः तस्य अल्पदक्षताम् एव सर्वे बहुधा श्लाघितवन्तः। अतः सः गच्छता कालेन आत्मानम् असाधारणनिष्णातं मतवान्।
किन्तु कविगोष्ठीषु कासुचित् यदा भागः गृहीतः तदा तेन स्वस्वरूपज्ञानं प्राप्तम्। आत्महीनताभावश्च तस्मिन् उत्पन्नः। काव्यरचनायां निरुत्साहः, चिन्ता च उत्पन्नः। यदा सः राजा जातः तदा महामन्त्री तस्य चिन्तां निवारयितुम् एकं मार्गं सूचितवान्। इदानीं राज्ये शान्तिसुभिक्षादयः सन्ति, महासमस्याः नासन्ति। अतः महाप्रतिभाशालिनाम् अत्यावश्यकता तु नास्ति। तदर्थं विशिष्टप्रतिभावतां भवतः आस्थाने उद्योगः न दातव्यः। सामान्याः एव आस्थानपदेषु नियोजनीयाः। प्रतिदिनं तेषां दर्शनतः अहम् एतेभ्यः श्रेष्ठः इति भावना भवति उदेति। आत्मविश्वासश्च वर्धिष्यते। आत्महीनभावना समूलं विनश्यति। किन्तु देशकार्ये प्रतिभावताम् अपि आवश्यकता कदाचित् भवेत् एव। अतः प्रतिभावतां कृते आश्रयस्य दानार्थं संसत् कापि आचरणीया। तत्र ते वसेयुः। सुखसौविध्यादयः तत्र कल्पनीयाः। विशिष्टावसरे ते मार्गदर्शनं कर्तुम् अर्हन्ति। एवं तेषां प्रतिभायाः उपयोगः देशेन प्राप्यते। अधिकाराभावात् ते शासनस्य नित्यकार्येषु हस्तक्षेपं कर्तुं न अर्हन्ति इति। महामन्त्रिणः आशयस्य अनुगुणं राज्ञा काचित् प्रतिभासंसद् आरचिता। तत्र कविकलाकारादीनां कृते योग्या वसतिव्यवस्था उपकल्पिता। विना परिश्रमं सुखेन आनन्देन च जीवन्तः कलाकारादयः निश्चिन्तजीवनं यापयन्ति स्म। तेषां प्रतिभायाः उपयोगः सामान्यैः जनैः न प्राप्यते स्म। अतः सामान्याः जनाः तेषां विषये आदरवन्तः न आसन्। तेभ्यः उत्तमम् आश्रमं कल्पितवतः राज्ञः विषये तु जनानां विशेषादरः प्रवृद्धः। राजा एकं सामान्यं जनं मन्त्रिणं कृतवान्। तादृशम् एव अन्यं सेनापतिं कृतवान् च। एतत् सर्वं ज्ञात्वा विवेकशर्मा संसदि वसद्भिः विद्वद्भिः मिलितवान्। तेषां गभीरं ज्ञानम् असदृशं पाण्डित्यं च दृष्ट्वा सः आश्चर्यचकितः। अन्योऽपि आश्चर्यजनकः विषयः तेन तत्र दृष्टः। तेषां सर्वेषां हस्ते तदीयाः कृतयः आसन्। ते ताः कृतीः प्रशंसन्तः उक्तवन्तः यत् समीक्षार्थं राजा एताः प्रेषितवान् अस्ति इति। तासां रचयितारं प्रत्यक्षं दृष्ट्वा आश्चर्यम् आनन्दं च अनुभूतवन्तः ते। विवेकशर्मा तेषां पण्डितानां पाण्डित्यं प्रशंसन् पृष्टवान्। पाण्डित्यवन्तः अपि भवन्तः किमर्थम् एवं शरणालये बन्दिजनाः इव अज्ञातजीवनं यापयन्ति? भवताम् उपस्थितिं जनाः न जानन्ति एव। भवतां प्रतिभायाः लाभः अपि तेषां कोऽपि जायमानः नास्ति। एवं किमर्थम् इति। तदा ते पण्डिताः उक्तवन्तः, वयं द्वित्रैः कारणैः अत्र वसन्तः स्मः। अत्र विद्वांसः, साहित्यकाराः, कलाकाराश्च एव निवसन्ति। अत्र वासतः तेषां विशेषः सहवासः प्राप्यते। अन्यच्च वयं प्रसिद्धिविषये विशेषासक्ताः न। अस्माकं मार्गदर्शनतः राजा प्रजाः च परोक्षतया लाभं प्राप्नुवन्ति एव। तस्मात् अस्माकं तृप्तिः अस्ति। अत्र सुखसौविध्यानि सन्ति। परिश्रमस्य न कापि आवश्यकता। अतः समग्रं समयं काव्यादिपरिशीलने यापयितुम् अर्हामः वयम् इति।
राज्ञः विषये एतत् सर्वं ज्ञात्वा अपि विवेकशर्मा पूर्वनिश्चितसमये राज्ञः आस्थानं गतवान्। तस्य कृतीनां विषये स्वाभिप्रायान् एवं प्रकाशितवान्। भवतः कृतिषु प्रयुक्ता भाषा उत्कृष्टा अस्ति। ललिता शैली दृश्यते, किन्तु भावानां परिपोषणं यथा योग्यं नास्ति। अतः भवतः कृतयः श्रेष्ठकाव्यपङ्क्तौ स्थातुम् अनर्हाः जाताः इति। विवेकशर्मणः स्पष्टोक्त्या राजा न खिन्नः। सः विवेकशर्मकृतीनां प्रशंसां कुर्वन्, भवान् प्रतिभावान् कविः। भवतः कृतयः उच्चस्तरीयाः, नास्ति सन्देहलेशोऽपि। अतः अस्माकं संसदि भवान् वासं यदि अङ्गीकुर्यात् तर्हि वयम् अनुगृहीताः स्याम इति उक्त्वा एकं रत्नहारं विवेकशर्मणे उपायनरूपेण दत्तवान्। विवेकशर्मा राज्ञः प्रस्तावं न अङ्गीकृतवान्। सः प्रतिभासंसदि वासं निराकृतवान्। अत्रान्तरे तेन ज्ञातम् आसीत् यत् केषाञ्चित् सामान्यकवीनां साहाय्येन काव्यरचनं करणीयम् इति राजा पूर्वम् एव निश्चितवान् अस्ति इति। सुखसौविध्यमये संसद्भवने विशेषप्रयोजनं विना स्थितिः तस्मै न अरोचत। अतः राज्ञः अनुज्ञां प्राप्य सः स्वग्रामं प्रति गतवान्। वेतालः एवं कथां समाप्य अवदत्, अये राजन्, विवेकशर्मा हस्तगतं सुवर्णावसरम् अपि किमर्थं परित्यक्तवान्? प्रतिभासंसदि वासः कृतः चेत् महाकवीनां महाजनानां च सहवासलाभः प्राप्तः अभविष्यत्। एतादृशम् उत्तमम् अवसरं परित्यक्तवान् विवेकशर्मा किं न अविवेकी? किमर्थं वा तेन तथा कृतम्? हितचिन्तकानाम् उपदेशः किमर्थं वा तेन निराकृतः? एतेषां प्रश्नानाम् उत्तरं जानन् अपि यदि भवान् नावदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः उक्तवान्, विवेकशर्मा न केवलं महाकविः, अपि तु सः उदात्तचिन्तनयुक्तः श्रेष्ठलक्ष्यसाधकः च आसीत्। अल्पश्रमसाध्या सामान्यजनप्रियता प्राप्तव्या इति तस्य इच्छा न आसीत्। महाकवित्वेन ख्यातिः लब्धव्या इति महात्वाकाङ्क्षा अपि तस्य न आसीत्। राजाश्रयप्राप्तीच्छा, स्वातन्त्र्यं परित्यक्तुं, भयकारणतः सत्यकथनं निराकर्तुं, सुखसौविध्यार्थं मिथ्याप्रशंसां प्राप्तुं च सः इच्छति स्म। प्रतिभासंसदि प्रतिभाशालिनः बहवः आसन्, किन्तु तेषां पुरतः उन्नतादर्शः कोऽपि न आसीत्। प्रतिभायाः उपयोगं कृत्वा महत्प्रयोजनं किमपि प्राप्तव्यम् इति चिन्तनं तेषां न आसीत्। राजाश्रये तिष्ठन्तः सुखसौविध्यमात्रप्राप्तौ आसक्ताः आसन् ते। राज्ञः अधमर्णतां गताः ते निर्भयम् अभिप्रायं वक्तुं सत्यांशं प्रकटयितुं वा न शक्नुवन्ति स्म। विवेकशर्मा तु धैर्येण राज्ञः कृतीनां स्पष्टविमर्शं कृतवान्। सत्याभिव्यक्तेः परिणामविषये अल्पम् अपि चिन्तां न प्राप्तवान् सः। अतिथिगृहे निवसतां कवीनां द्वारा राजा मिथ्याप्रशंसां प्राप्तुम् एव प्रतिभासंसदि प्रतिभावताम् आश्रयं कल्पयति इति तेन यदा ज्ञातं तदा सः अवगतवान् यत् मम प्रतिभायाः उचितः उपयोगः अत्र न भविष्यति इति। योग्यतायाः आधारेण एव मया जनप्रियता सम्पादनीया। मम काव्यं सामान्यजनानां जिह्वासु अपि नृत्येत्।
मम काव्यं पठितवतां जीवनं परिष्कृतं भवेत्। जनेषु उदात्तजीवनबीजारोपणम् एव काव्यस्य मुख्यं प्रयोजनम् इति चिन्तनम् आसीत् विवेकशर्मणः। राजास्थाने आश्रयप्राप्तितः एतादृशचिन्तनस्य क्रियान्वयं न अभविष्यत्। यदि राजास्थाने स्थीयते तर्हि चाटुकारिताम् अवलम्ब्य राज्ञः इच्छानिच्छानुगुणं व्यवहरता सुखं प्राप्येत, न तु तृप्तिः इति निश्चित्य विवेकशर्मा राजाश्रयं निराकृतवान्। एवं कुर्वता तेन विवेकिता एव प्रदर्शिता, न तु अविवेकः इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा यथा पूर्वं वृक्षशाखाम् अवलम्बितवान्।